ॐ विभूत्यै नमः। ॐ सुरभ्ये नमः। ॐ परमात्मिकायै नमः। ॐ ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ हविषे नमः। ॐ यज्ञमयाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। स्वाय नमः। ॐ गिरीशाय नमः। ॐ गिरीशाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्वने नमः। ॐ गिरिप्रियाय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुभविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपर्शवे नमः। ॐ अजाय नमः। ॐ पाशविमोकाय नमः। ॐ कृत्तिवाससे नमः। ॐ पुरा ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ सत्सेकराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणये नमः। ॐ खडवाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिविविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ सर्वाय नमः। ॐ त्रिलोकीशाय नमः। ॐ श्रीकण्ठाय नमः। ॐ शिवप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामालये नमः। ॐ अन्धकासुरशोधनाय नमः। ॐ मृगपालये नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्काय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः।